ॐ श्री गणेशाय नमः। ॐ श्री विष्णवे नमः। विष्णुं विशालारुणपद्मनेत्रं विभान्तमीशाभुजयोनिपूजितं सनातनं षण्मतिशोदितं परं पुमां समाद्यं सततं प्रपद्ये। कल्याणदं कामफलप्रदायकं कारुण्यरूपं कलिकल्मषघ्नं कलानिधिं कामतनूजमाद्यं नमामि लक्ष्मीशमहं महान्तं। पीताम्बरं भुङ्गनिभं पितामह प्रमुख्यवन्द्यं जगदादिदेवं किरीटकेयूरमुखे प्रशोभितं श्रीकेशवं सन्ततमानतोऽस्मि। भुजङ्गतल्पं भुवनैकनाथं पुनः पुनः स्वीकृतकायमाद्यं पुरन्दराद्यैरपि वन्दितं सदा मुकुन्दमद्यन्तमनोहरं भजे। क्षीराबुरां से सविधः स्फुरन्तं शयानमाद्यन्तविहीनमव्ययं सत्सेवितं सारसनाभमुच्चैः विघोषितं केशिनिषूदनं भजे। भक्तार्तिहन्तारमहर्निशं तं मुनीन्द्रपुष्पाञ्जलिपादपङ्कजं भवग्नमाधारमहाश्रयं परं परापरं पङ्कजलोचनं भजे। नारायणं दानवकाननानलं नताप्रियं नामविहीनमव्ययम् हन्तुं भुवो भारमनन्तविग्रहं स्वस्वीकुतक्ष्मावरमीडितोऽस्मि। नमोऽस्तु ते नाथवरप्रदायिन नमोऽस्तु ते केशवकिङ्करोऽस्मि। नमोऽस्तु ते नारदपूजिताङ्घ्रे नमो नमस्त्वच्चरणं प्रपद्ये। विष्णवष्टकमिदं पुण्यं यः पठेद्भक्तितो नरः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति। ॐ श्री गणेशाय नमः। ॐ श्री विष्णवे नमः। विष्णुं विशालारुणपद्मनेत्रं विभान्तमीशाभुजयोनिपूजितं सनातनं षण्मतिशोदितं परं पुमां समाद्यं सततं प्रपद्ये। कल्याणदं कामफलप्रदायकं कारुण्यरूपं कलिकल्मषघ्नं कलानिधिं कामतनूजमाद्यं नमामि लक्ष्मीशमहं महान्तं। पीताम्बरं भुङ्गनिभं पितामह प्रमुख्यवन्द्यं जगदादिदेवं किरीटकेयूरमुखे प्रशोभितं श्रीकेशवं सन्ततमानतोऽस्मि। भुजङ्गतल्पं भुवनैकनाथं पुनः पुनः स्वीकृतकायमाद्यं पुरन्दराद्यैरपि वन्दितं सदा मुकुन्दमद्यन्तमनोहरं भजे। क्षीराबुरांसे सविधः स्फुरन्तं शयानमाद्यन्तविहीनमव्ययं सत्सेवितं सारसनाभमुच्चैः विघोषितं केशिनिषूदनं भजे। भक्तार्तिहन्तारमहर्निशं तं मुनीन्द्रपुष्पाञ्जलिपादपङ्कजं भवग्नमाधारमहाश्रयं परं परापरं पङ्कजलोचनं भजे। नारायणं दानवकाननाललं नताप्रियं नामविहीनमव्ययं हन्तुं भुवो भारमनन्तविग्रहं स्वस्वीकुतक्ष्मावरमीडितोऽस्मि। नमोऽस्तु ते नाथ वरप्रदायिन नमोऽस्तु ते केशवकिङ्करोऽस्मि। नमोऽस्तु ते नारदपूजिताङ्घ्रे नमो नमस्त्वच्चरणं प्रपद्ये। विश्रणवष्टकमिदं पुण्यं यः पठेद्भक्तितो नरः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति। ॐ श्री गणेशाय नमः। ॐ श्री विष्णवे नमः। विष्णुं विशालारुणपद्मनेत्रं विभान्तमीशाभुजयोनिपूजितं सनातनं षण्मतिशोदितं परं पुमां समाद्यं सततं प्रपद्ये। कल्याणदं कामफलप्रदायकं कारुण्यरूपं कलिकल्मषघ्नं कलानिधिं कामतनूजमाद्यं नमामि लक्ष्मीशमहं महान्तं। पीताम्बरं भुङ्गनिभं पितामह प्रमोक्षवन्द्यं जगदादिदेवं किरीटकेयूरमुखे प्रशोभितं श्रीकेशवं सन्ततमानतोऽस्मि। भुजङ्गतल्पं भुवनैकनाथं पुनः पुनः स्वीकृतकायमाद्यं पुरन्दराद्यैरपि वन्दितं सदा मुकुन्दमद्यन्तमनोहरं भजे। क्षीराबुरांसे सविधः स्फुरन्तं शयानमाद्यन्तविहीनमव्ययं सत्सेवितं सारसनाभमुच्चैः विघोषितं केशिनिषूदनं भजे। भक्तार्तिहन्तारमहर्निशं तं मुनीन्द्रपुष्पाञ्जलिपादपङ्कजं भवग्नमाधारमहाश्रयं परं परापरं पङ्कजलोचनं भजे। नारायणं दानवकाननाललं नताप्रियं नामविहीनमव्ययं हन्तुं भुवो भारमनन्तविग्रहं स्वस्वीकुतक्ष्मावरमीडितोऽस्मि। नमोऽस्तु ते नाथ वरप्रदायिन नमोऽस्तु ते केशव किङ्करोऽस्मि। नमोऽस्तु ते नारद पूजिताङ्घ्रे नमो नमस्त्वच्चरणं प्रपद्ये। विस्रणवष्टकमिदं पुण्यं यः पठेद्भक्तितो नरः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति। ॐ श्री गणेशाय नमः। ॐ श्री विष्णवे नमः। विष्णुं विशालारुणपद्मनेत्रं विभान्तमीशाभुजयोनिपूजितं सनातनं षण्मतिशोदितं परं पुमां समाद्यं सततं प्रपद्ये। कल्याणदं कामफलप्रदायकं कारुण्यरूपं कलिकल्मषघ्नं कलानिधिं कामतनूजमाद्यं नमामि लक्ष्मीशमहं महान्तं। पीताम्बरं भुङ्गनिभं पितामह प्रमुख्यवन्द्यं जगदादिदेवं किरीटकेयूरमुखे प्रशोभितं श्रीकेशवं सन्ततमानतोऽस्मि। भुजङ्गतल्पं भुवनैकनाथं पुनः पुनः स्वीकृतकायमाद्यं पुरन्दराद्यैरपि वन्दितं सदा मुकुन्दमद्यन्तमनोहरं भजे। क्षीराबुरांसे सविधः स्फुरन्तं शयानमाद्यन्तविहीनमव्ययं सत्सेवितं सारसनाभमुच्चैः विघोषितं केशिनिषूदनं भजे। भक्तार्तिहन्तारमहर्निशं तं मुनीन्द्रपुष्पाञ्जलिपादपङ्कजं भवग्नमाधारमहाश्रयं परं परापरं पङ्कजलोचनं भजे। नारायणं दानवकाननाललं नताप्रियं नामविहीनमव्ययं हन्तुं भुवो भारमनन्तविग्रहं स्वस्वीकुतक्ष्मावरमीडितोऽस्मि। नमोऽस्तु ते नाथ वरप्रदायिन नमोऽस्तु ते केशव किङ्करोऽस्मि। नमोऽस्तु ते नारद पूजिताङ्घ्रे नमो नमस्त्वच्चरणं प्रपद्ये। विस्रणवष्टकमिदं पुण्यं यः पठेद्भक्तितो नरः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति। ॐ श्री गणेशाय नमः। ॐ श्री विष्णवे नमः। विष्णुं विशालारुणपद्मनेत्रं विभान्तमीशाभुजयोनिपूजितं सनातनं षण्मतिशोदितं परं पुमां समाद्यं सततं प्रपद्ये। कल्याणदं कामफलप्रदायकं कारुण्यरूपं कलिकल्मषघ्नं कलानिधिं कामतनूजमाद्यं नमामि लक्ष्मीशमहं महान्तं। पीताम्बरं भुङ्गनिभं पितामह प्रमोक्षवन्द्यं जगदादिदेवं किरीटकेयूरमुखे प्रशोभितं श्रीकेशवं सन्ततमानतोऽस्मि। भुजङ्गतल्पं भुवनैकनाथं पुनः पुनः स्वीकृतकायमाद्यं पुरन्दराद्यैरपि वन्दितं सदा मुकुन्दमद्यन्तमनोहरं भजे। क्षीराबुरांसे सविधः स्फुरन्तं शयानमाद्यन्तविहीनमव्ययं सत्सेवितं सारसनाभमुच्चैः विघोषितं केशिनिषूदनं भजे। भक्तार्तिहन्तारमहर्निशं तं मुनीन्द्रपुष्पाञ्जलिपादपङ्कजं भवग्नमाधारमहाश्रयं परं परापरं पङ्कजलोचनं भजे। नारायणं दानवकाननानलं नताप्रियं नामविहीनमव्ययं हन्तुं भुवो भारमनन्तविग्रहं स्वस्वीकुतक्ष्मावरमीडितोऽस्मि। नमोऽस्तु ते नाथ वरप्रदायिन नमोऽस्तु ते केशव किङ्करोऽस्मि। नमोऽस्तु ते नारदपूजिताङ्घ्रे नमो नमस्त्वच्चरणं प्रपद्ये। विश्रणवष्टकमिदं पुण्यं यः पठेद्भक्तितो नरः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति।